श्री षोडशायुधस्तोत्रम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। स्वसङ्कल्पकलाकल्पैरायुधैरायुधेश्वरः जुष्टः षोडशभिर्दिव्यैर्जुषतां वः परः पुमान्। स्वसङ्कल्पकलाकल्पैरायुधैरायुधेश्वरः जुष्टः षोडशभिर्दिव्यैर्जुषतां वः परः पुमान्। यदा यत्तं जगच्चक्रं कालचक्रं च शाश्वतम् पातु वस्तत्परं चक्रं चक्ररूपस्य चक्रिणः। यत्प्रसूतिशतैरासन् रुद्राः परशुलाञ्छनाः स दिव्यो हेतिराजस्य परशुः परिपातु वः। हेलया हेतिराजेन यस्मिन् दैत्याः समुद्धृते शकुन्ता इव धावन्ति सकुन्तः पालयेत वः। दैत्यदानवमुख्यानां दण्ड्यानां येन दण्डनम् हेति दण्डेश दण्डोऽसौ भवतां दण्डयेद्विषः। अनन्यान्वयभक्तानां रुन्धनाशामतङ्गजान् अनङ्कुशविहारो वः पातु हेतीश्वराङ्कुशः। सम्भूय शलभायन्ते यत्र पापानि देहिनाम् स पातु शतवक्त्राग्निहेतिर्हेतीश्वरस्य वः। अविद्यां स्वप्रकाशेन विद्यारूपश्छिनत्ति यः स सुदर्शननिस्त्रिंशः सौतु वस्तत्वदर्शनम्। क्रियाशक्तिगुणो विष्णोर्यो भवत्यतिशक्तिमान् अकुण्ठशक्तिः सा शक्तिरशक्तिं वारयेत वः। तारत्वं यस्य संस्थाने शब्दे च परिदृश्यते प्रभोः प्रहरणेन्द्रस्य पाञ्चजन्यः स पातु वः। यं सात्विकमहङ्कारम् आमनन्त्यक्षसायकम् अव्याद्वश्चक्ररूपस्य तद्धनुष्यार्ङ्गधन्वनः। आयुधेन्द्रेण येनैव विश्वसर्गो विरच्यते स वः सौदर्शनः कुर्यात् पाशः पाशविमोचनम्। विहारो येन देवस्य विश्वक्षेत्रकृषीवलः व्यज्यते तेन सीरेण नासीरविजयोऽस्तु वः। आयुधानामहं वज्रम् इत्यगीयत यः स वः। अव्याद्धेतीशवज्रोऽसौ अदधीच्यस्थिसम्भवः। विश्वसंहृतिशक्तिर्या विश्रुता बुद्धिरूपिणी सा वः सौदर्शनी भूयात् गदप्रशमनी गदा। यात्यतिक्षोदशालित्वम् मुसलो येन तेन वः। हेतीशमुसलेनाशु भिद्यताम् मोहमौसलम्। शूलिदृष्टमनोर्वाच्यो येन शूलयति द्विषः भवतां तेन भवता त्रिशूलेन विशूलता। अस्त्रग्रामस्य कृत्स्नस्य प्रसूतिं यं प्रचक्षते सोऽव्यात् सुदर्शनो विश्वम् आयुधैः षोडशायुधः। अस्त्रग्रामस्य कृत्स्नस्य प्रसूतिं यं प्रचक्षते सोऽव्यात् सुदर्शनो विश्वम् आयुधैः षोडशायुधः। श्रीमद्वेङ्कटनाथेन श्रेयसे भूयसे सताम् कृतेयमायुधेन्द्रस्य षोडशायुधसंस्तुतिः। श्रीमद्वेङ्कटनाथेन श्रेयसे भूयसे सताम् कृतेयमायुधेन्द्रस्य षोडशायुधसंस्तुतिः। कवितार्किकसिंहाय
कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।